ॐ देवी चन्द्रघण्टायै नमः। पिण्डज प्रवरा कैर्युता प्रसादं तनुते मयं चन्द्रघण्टेति विश्रुता। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखराम् सिंहारूढा चन्द्रघण्टा यशस्विनी मणिपुरस्थितां तृतीयदुर्गात्रिनेत्रां खङ्गगदात्रिशूलचापशरपद्मकमण्डलुमाला वराभे करां प्रफुल्लवन्दना विवाधारा कान्तकपोलां तुगं कुचां कमनीयां लावण्यां क्षीणकटे नितम्बनी आपद उद्धारिणी त्वं हि आद्या शक्तिः शुभपरां अनिमादि सिद्धिदा चन्द्रघण्टे प्रणमाम्यहम् चन्द्रमुखी इष्टदात्री इष्टं मन्त्रस्वरूपिणी धनदात्री आनन्ददात्री चन्द्रघण्टे प्रणमाम्यहम्। नानारूपधारिणी इच्छामयि ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहम्। रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टास्य कवचं सर्वसिद्धिदायकम् विनान्यासं विना विनियोगं विना शापोद्धा विना होमम् स्नानं शौचादि नास्ति
श्रद्धा मात्रेण सिद्धिदाम् कुशिष्याम् कुटिलाय वञ्चकाय निन्दकाय च न दातव्यम् न दातव्यम् न दातव्यम् कदाचितम् देवी सर्वभूतेषु चन्द्रघण्टा रूपेण संस्थिता नमस्तस्यै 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 नमो